వేద సంస్కృతం బీసీఈ 1500 కన్నా పురాతనమైనది. సంస్కృత భాషను కాపాడుకోవడం మన బాధ్యత. సంస్కృత భాష అభివృద్ధికి మాతో పాటు చేయి కలపండి. అందరం కలిసి సంస్కృత భాషను సామాన్యుల భాషగా చేద్దాం. 95 న్యూస్ నడుం బిగించింది. మరి మీరేటు రండి మాతో పాటు ఈ బృహత్ కార్యక్రమంలో మీరు భాగస్వాములు కండి. మీరు సంప్రదించవలసిన నంబర్ 9912696750. నమస్తే మిత్రాని, పంచనవతిः वार्तावाहिनी संस्कृत कार्यक्रमाय स्वागतं सुस्वागतं। मित्राणि, अद्य संस्कृतभाषायाः वैशिष्ट्यं माहात्म्यं संस्कृत संभाषणस्य प्रचार प्रसारे तत्र तावत् कीदृशाः उपायाः आचरणीयाः, कीदृशरूपेण वयं मिलित्वा सम्भूय संघटनात्मकरूपेण प्रेम्णा आत्मीयेन च अग्रे गत्वा जनं जनं प्रति संस्कृत संभाषणं आन्दोलनं नेतुं वयं किं कुर्याम इति विषये चिन्तयेम। अत्र श्री चमू कृष्णाश्री इति महोदयः संस्कृतज्ञान् सर्वान् अपि प्रेरयितुं संस्कृत संभाषणं तत्र बालान् एवमेव तरुणान् प्रौढजनान् सर्वविधान् जनान् पाठयितुं सहस्राधिक तत्र शिबिराणि सः महोदयः स्वयं चालयित्वा एवं च संस्कृतभारती इति नाम्न्याः तत्र संस्थां च संस्थाप्य शताधिक सहस्राधिक लक्षाधिक संस्कृत संभाषण आचार्यान् गुरुञ्च निर्मितवान् आसीत्। अत्यद्भुत 10 दिनात्मक पाठ्यप्रणिकाम् एकां निर्मीय इदानीम् अहं संस्कृतेन वदामि इत्युक्ते सा पाठ्यप्रणिका एव मूलभूतरूपेण पूर्वम् आसीत्, इदानीमपि अस्ति, भाविकालेपि भविष्यति। तादृशीं दिव्यां भव्यां संस्कृतसम्भाषणं पाठयितुम् एकां तत्र 10 दिनात्मकं पाठ्यप्रणिकां निर्मीय संस्कृतसम्भाषणं तत्र सामान्यजनं प्रति अपि यथा गच्छेत् तादृशरूपेण सः संस्कृतसम्भाषिणः जनान् निर्मितवान् आसीत्। संस्कृतं तत्र इदानीं पाठयितुं सर्वेपि भारते वयं पश्येम, सहस्राधिकगुरवः निस्वार्थरूपेण मातरं त्यक्त्वा पितरं त्यक्त्वा सुखं त्यक्त्वा भोगं त्यक्त्वा सर्वविधानि अपि ऐश्वर्याणि त्यक्त्वा तत्र सर्वेषु अपि भारते सर्वेषु अपि राज्येषु विदेशेषु च शिबिराणि तत्र चालयन् संस्कृतशिबिराणां माध्यमेन जनान् सर्वान् अपि संस्कृतसम्भाषणलोकं प्रति आनेतुं पूर्ण तत्र सर्वसमर्पितचित्ताः तत्र बहवः पूर्वम् आसन्, इदानीमपि सन्ति, भाविकालेपि भविष्यन्ति। तादृशेषु पुरुषेषु अन्यतमः अस्ति अस्माकं तत्र चमू कृष्णाश्री वर्यः। तादृशः महोदयः एकं निबन्धं लिखितवान् आसीत्। तं निबन्धम् अहं सर्वानपि जनान् प्रेरयितुं तत्र किं वदामः पठित्वा अहं श्रावयामि। अत्र सर्वः अपि जनः संस्था संघटनं वा जीवनयात्रायां मध्ये आत्मावलोकनम् आत्मनिरीक्षणं मूल्याङ्कनं सिंहावलोकनं वा कुर्यात् इति अपेक्षा अस्ति। अस्य अर्थः अस्ति सर्वः अपि जनः, प्रत्येकः अपि पुरुषः संस्था वा भवतु संघटनं वा भवतु जीवनयात्रायां बाल्यावस्थायां तरुणावस्थायाम् एव प्रौढ अवस्थायाम् एवं गृह निर्माण अवस्थायां वा भवतु मध्ये मध्ये आत्मावलोकनम् आत्मचिन्तनम् आत्मनिरीक्षणं मूल्याङ्कनं सिंहावलोकनं वा कुर्यात् इति अपेक्षा अस्ति इति वयं सर्वदापि भावयेम इति सः अस्मान् सूचयति, अस्मान् प्रेरयति। तो लक्ष्यानुगुणं योजनानुगुणं च प्रगतिः जायमाना अस्ति उत न, यदि न्यूनताः सन्ति तर्हि ताः काः, मध्ये मार्गे के परिष्काराः करणीयाः इति चिन्तनं सर्वेण अपि करणीयम्। एतादृशरूपेण सः वदति, महोदयः मम प्रगतिः कीदृशरूपेण जायमाना अस्ति, भवान् एकां संस्थां स्थापितवान्, तस्याः संस्थायाः उन्नतिः अपि च अवनतिः कीदृशरूपेण जायमाना अस्ति इति एकवारं वयम् सिंहावलोकनं कृत्वा यदि ज्ञास्यामः, यदि स्वयं वयं जानीयामः चिन्तयेम,
तर्हि सर्वासां समस्यानां निश्चयेन परिष्काराः मिलन्ति एव। अतः संस्कृतप्रचारक्षेत्रस्य कार्यकर्तारः वयं सर्वे सम्भूय संस्कृतस्य विकासाय समग्ररूपेण चिन्तनं कर्तुं पूर्वभावी रूपेण सकृत आत्मावलोकनं संस्कृतज्ञानां संस्कृत अनुरागिणां च मध्ये राष्ट्रीयपरिचर्यारूपेण भवेत्। मित्राणि, संस्कृतसम्भाषणं दिनं दिनं स्पृशेदित्युक्ते तत्र विविधाः उपायाः अस्माभिः तत्र चिन्तनीयाः भवन्ति। प्रत्येकः मनुष्यः तेलुगुभाषा इव, हिन्दीभाषा इव, आङ्ग्लभाषा इव संस्कृतेनापि अनर्गळरूपेण सम्भाषणं कुर्यात् इत्युक्ते तत्र के उपायाः वर्तन्ते, कानि तत्र चिन्तनानि कृत्वा अस्माभिः अग्रे गन्तव्यम् इति विषये बहु सम्यक्तया प्रेरणादायकम् एकं व्यासम् अत्र लिखितवान् आसीत्। वयम् एतानि पदानि, एतानि वाक्यानि, वाक्येषु विद्यमान सन्देशान्, आदेशान्, उपदेशान्, मार्गदर्शनानि च यदि चिन्तयेम तर्हि संस्कृतभाषा अपि मातृभाषास्थानं सम्प्राप्य बालाः सर्वेपि संस्कृतेन अटन्तः, भ्रमन्तः, क्रीडन्तः, संस्कृतेन अस्माकं तत्र किं वदामः, क्रिकेट् क्रीडायाः व्याख्यानं भवति, संस्कृतेन अवधानिनः भवन्ति, संस्कृतेन सर्वविधाः जनाः तत्र तावत् श्लोकान् विरचय्य, पद्य मन्त्रान् एवं गद्यानि च विरचय्य ते सर्वेपि कवयः, पंडिताः, ऋषयश्च भवन्ति। अतः संस्कृतसम्भाषणमाध्यमेन वयं तत्र शास्त्रकार्यं, देवकार्यं, देशभक्तिकार्यं साधयितुं के तत्र काः समस्याः सन्ति तासां समस्यानां सर्वासमपि निवारणाय के उपायाः अस्माभिः चिन्तनीयाः इति विषये सम्यक्तया विवृतवान् आसीत् तत्र। एवं च सः वदति, प्रथमं तावत् देशे सर्वत्र संस्कृतज्ञाः स्वयं चिन्तनं कुर्युः, पश्चात् परस्परं चर्चा कुर्युः च। वयं परस्पर चर्चा कारणेन अस्माकं चर्चां कुर्याम, अस्माकं समस्याः सर्वाः अपि अपगताः भवन्ति। चर्चा इत्युक्ते एव अद्भुतरूपेण, शास्त्रीयरूपेण समानमेकं लक्ष्यं स्वीकृत्य, समानमेकं किं वदामः भावनां स्वीकृत्य सङ्ग्रहणम् एकं सम्यक्ते विरचय्य वयं यदि चर्चां च कुर्याम तर्हि निश्चयेन अस्माभिः सङ्कल्पित सर्वाणि अपि तत्र चिन्तनानि पूरितानि भवन्ति। पुनः अखण्ड संस्कृतभारतस्य, सम्भाषणभारतस्य च निर्माणं भवितुमर्हति। अस्माकं लक्ष्यं किमस्ति? प्रत्येकः जनः मातृभाषा इव संस्कृतेन धारापातेन सम्भाषणं कुर्यात्। तादृशानि दिव्यानि भव्यानि वाक्यानि सर्वाण्यपि निर्माय सः जनः देशभक्तः जनः भवेत्। पूर्वं कृतयुगे, त्रेतायुगे, द्वापरयुगे च श्रीकृष्णः संस्कृतेन सम्भाषणं कृत्वा एव भारतस्य वैशिष्ट्यं, भारतस्य माहात्म्यं च सर्वत्र प्रचारं कृतवान् आसीत्। न केवलं रामः, अस्माकं संस्कृतभाषा कवीन् वयं पश्येम, वाल्मीकिसदृशः, वेदव्यासः, भवभूतिः, कालिदासः, एवञ्च तत्र बहवः महिला कवयित्र्यः अपि आसन्, इदानीमपि सन्ति। तादृशाः जनाः निर्मिताः भवेयुः इत्युक्ते संस्कृतसम्भाषणतः किं वत् शास्त्रपर्यन्तम् अस्माभिः कथं गन्तव्यम् इति विषये वयं चिन्तयेम। पूर्वं संस्कृतेन लीलया अवलीलया अवधानम् आशुकवित्वं च सम्यक्तया वदन्ति स्म। तादृशकवयः इदानीमपि सन्ति। तादृशानां कवीनां, पण्डितानां, ऋषीणां च निर्माणमपि वयं कर्तुं सिद्धाः भवेम। तदर्थं सम्भाषणसंस्कृतम् एकं महद् सोपानरूपेण उपयोगाय भवति इति वयं सर्वदापि भावयेम। तथा चिन्तनार्थं, चर्चार्थं च कश्चन आधारः आवश्यकः। तदर्थं मूलभूताः प्रश्नाः के स्युः इति चिन्तनाय शताधिकप्रश्नानां सङ्ग्रहः कृतः। तेभ्यः प्रश्नेभ्यः मुख्यभूताः 10 प्रश्नाः चिताः, ते अत्र अधः दत्ताः सन्ति। एतेषां प्रश्नानाम् उत्तराणि अस्माभिः सुष्ठु अन्विष्टानि चेत् संस्कृतक्षेत्रस्य मूलरोगस्य अवगमनम्, उपचारः च भवेताम्। मूल्याङ्कनम् इति निमित्तेन अस्माभिः परदूषणं न करणीयं। वयं मूल्याङ्कनं कुर्मः, तस्य महोदयस्य स्थितिः का अस्ति, कः पुरुषः, कः देशः, कः समाजः अस्मान् सर्वानपि उद्धरति, संस्कृतसम्भाषणं प्रति वयं कं समाजम् आनेतुं शक्नुयाम इति विषये
वयं कदापि वयं प्रेम्णा आत्मीयेन अनुरागेण एते सर्वेपि जनाः अस्माकं कुटुम्बसभ्याः इत्येव मत्वा अग्रे गच्छेम, किन्तु कदापि परदूषणं न करणीयं। परदूषणं कदापि न अस्माभिः न करणीयं, वयं न कुर्यामः। परदूषणेन जनाः सर्वेपि दूरङ्गताः भवन्ति, विघटिताः भवन्ति। माता वा भवतु, पिता वा भवतु, पुत्रः भवतु, पुत्री वा भवतु, मित्रं वा भवतु, सखी वा भवतु, सखः वा भवतु, बन्धुः वा भवतु, यः कोऽपि वा भवतु, तत्र तावत् यदि दूषणं कुर्मः तर्हि सर्वेपि जनाः दूरङ्गताः भवन्ति। अतः परदूषणं नाम समाजदूषणं, सर्वकारदूषणं, राजनीतिदलानां राजनीतिज्ञानां च दूषणं, सर्वकारीय अधिकारिणां दूषणं वा तद् न करणीयं। यतः तेषां दूषणेन विमर्शनेन वा वयम् आत्मावलोकनं कृतवन्तः न भवामः। आत्मावलोकनाय आत्मकेन्द्रितं चिन्तनं करणीयं, न तु परकेन्द्रितं। परे जनाः अस्मत् आधीनाः न भवन्ति। ये अस्मद् आधीनाः न तान् केन्द्रीकृत्य चिन्तनं योजनाः च यदि कुर्मः तर्हि सफलता न्यूनता भवेत्। यथा सफलता न्यूना भवेत् तर्हि सफलता न्यूना भवेत्। यदा स्वतन्त्रभारते अद्यावधि जातं तस्मात् अस्माभिः अस्मत्केन्द्रितम् एव, अर्थात् संस्कृतज्ञकेन्द्रितम् एव चिन्तनं करणीयं। संस्कृतज्ञाः वयं अस्मदीयं बलं वर्धयित्वा, संस्कृतज्ञाः वयम् अस्मदीयं बलं वर्धयित्वा अस्मदीयकार्यः परेषु परिवर्तनम् आनयेम। अस्मदीयकार्यैः अस्माकं क्रियया एव, अस्माकं त्यागगुणेन, अस्माकं तनु मन धन समर्पण हृदयेन परेषु परिवर्तनम् आनेतुं प्रयत्नं कुर्याम। यत्र त्यागः भवति तत्र प्रेम भवति, यत्र त्यागः भवति तत्र काम क्रोध लोभ मोह मद मात्सर्याणि सर्वाणि अपि उत्पादितानि भवन्ति। अतः त्यागगुणः अस्माभिः तत्र तावत् पूर्ण बुद्धौ मनसि हृदये रक्ते कणे च सेवागुणः त्यागगुणः च तत्र अस्माभिः निक्षेप्तव्यः। अन्तः तत्र यथा प्रवहेत् त्यागगुणः तादृशरूपेण अभ्यासः करणीयः, ध्यानं करणीयं, योगासनानि कुर्यामः। त्यागगुणम् एव सेवागुणः एव, सेवागुणकारणेन एव मनुष्यः देवः भवति। सेवागुणकारणेन एव मनुष्यः माता भवति, पिता भवति, गुरुः भवति, नायकः भवति। सर्वमपि सेवा तत्परेण सेवागुणेन त्यागगुणेन एव भवति इति सर्वदा अपि वयं चिन्तयेम। अतः वयं प्रेम्णा एव व्यवहारं कृत्वा वयं संस्कृतसम्भाषणकार्यम् अग्रे नेष्यामः। आत्मकेन्द्रितानि किं वदामः तत्र चिन्तनानि कृत्वा एव अग्रे गच्छेम। अतः परावलोकनं न आत्मावलोकनम् इति अस्माकं भगवद्गीता अपि भवति। आत्मना आत्मानम् उद्धरेत्। एवं अन्येषां दोषान् वयं न पश्येम, स्वकीयान् दोषान् दृष्ट्वा अस्माकं तत्र किं परिवर्तनं कथम्, अस्माकं तत्र तावत् किं व्यवहारः कथं भवेत्, अस्माकं भाषणशैली कथं भवेत्, अस्माकं गमनं भ्रमणं पठनं लेखनम् आदर्शरूपेण अस्ति वा न वा, भाषणं च आदर्शरूपेण अस्ति वा न वा इति आत्मावलोकनं कृत्वा वयम् इन्द्रियनिग्रहरूपेण यदि समाजे जीवेम तर्हि तादृशः त्यागगुणः एव अस्माकं लक्ष्यम्, अस्माकं ध्येयम्। अस्माभिः चिन्तितानि सर्वाणि अपि कार्याणि तत्र जनमनस्सु तत्र मुद्रितानि भवन्ति, साधितानि च भवन्ति। तादृशव्यवहारः एव किं वदामः अस्मान् रक्षति, अस्माकं भावजालं रक्षति, अस्माकं गुणान् च रक्षति, अस्माकं लक्ष्यं ध्येयं च अग्रे किं वदामः नयति। अतः आत्मावलोकनस्य निमित्तेन आत्मनिन्दनमपि न कुर्याम। आत्मनिन्दनं परनिन्दनं च दोषाय भवति इति शास्त्रं वदति इति कारणेन वयं सर्वदा संस्कृतज्ञाः भारतीयाः वयं तादृशाः संस्कृतशिक्षकाः एतादृशाः प्राध्यापकाः एव कुर्वन्ति, पण्डिताः तथा कुर्वन्ति इति एतादृशरूपेण अस्माकं मध्ये अस्मदीयानां परस्परम् आक्षेपकरणं दूषणम् आरोपप्रत्यारोपकरणं च न उचितम्।
सः पंडितः तादृशः अस्ति, सः कविः तादृशः अस्ति, एतादृशः अस्ति, तत्र एतादृश किं वदामः समस्याः सन्ति, सर्वान् अपि विषयान् विस्मृत्य वयं त्यागभावनया सेवाभावनया चिन्तितम् एकं लक्ष्यं स्वीकृत्य संभाषणसंस्कृतकार्यम् अग्रे वयं नयेम। यतः एतत् संभाषणसंस्कृतकार्यमिदस्ति सरस्वत्याः कार्यमस्ति, लक्ष्म्याः कार्यमस्ति, पार्वत्याः कार्यमस्ति, एतत् पूजासदृशकार्यमस्ति। शताधिकयज्ञानि यदि वयं कुर्यामः अनन्तरं कीदृश तत्र पुण्यम् आगच्छति, तस्मादपि अपेक्षया किं वदामः तस्याः अपि अपेक्षया तत्र तावत् पुण्यं संस्कृतसम्भाषणशिबिरचालनेन आगच्छति। अतः संस्कृतसम्भाषणशिबिरचालनम् इत्युक्ते महदेकं कौशलम्, एकं त्यागगुणः अपि तत्र आवश्यकः भवति। अतः न्यूनतानां विमर्शः अवश्यं करणीयः। न्यूनतानां विषये विमर्शः न चिन्तनम् अवश्यं कुर्यामः, परं विमर्शनस्य चिन्तनस्य च काचित् योग्या रीतिः भवेत्। पूज्यमाना भाषा सुचिन्तिता स्यात्। अस्माभिः तत्र प्रयुज्यमाना भाषा पूज्यमाना भाषा इव सम्यक्तया सुष्ठुरूपेण भवेत्। एवमेव यदि तथा न क्रियते तर्हि उद्दिष्टं न सिद्ध्येत्। अस्माभिः यद् सङ्कल्पितं यदस्ति तत् यदि तादृशभावना न भवति तर्हि न सिद्ध्यति प्रायः। अतः अन्यः एव कोऽपि विपरिणामः भवेत् च। उदाहरणार्थं संस्कृतज्ञाः इव संस्कृतेन न वदन्ति इति वाक्यस्य यः आशयः अस्ति तम् एव आशयं सर्वैः संस्कृतज्ञैः संस्कृतेन भाषणीयम् इत्यस्य आवश्यकता अस्ति इति वाक्येन यदि कथयेम तर्हि उचितं भवेत्। यतः प्रथमवाक्यस्य पौनःपुन्येन कथनेन वयमेव अस्मदीयानां विषये घृणाम् उत्पादयामः। संस्कृतज्ञः संस्कृतिं न वदति न वदेम। यदि संस्कृतज्ञः अपि संस्कृतेन वदति तर्हि इतोपि सम्यक् भवति। इतोपि संस्कृतज्ञानां तत्र संस्कृतभाषा श्लोकानां स्तोत्राणां पदानां च प्रसारः लीलया अवलीलया भवति। अतः यदि संस्कृतज्ञः अपि संस्कृतेन सम्भाषणं करोति तर्हि किं वा देशस्य विकासाय, स्वकीयविकासाय, गृहस्य विकासाय, ग्रामस्य विकासाय, भाषायाः च विकासाय तत् कल्पते इति भवति इति वयं प्रेम्णा आत्मीयेन संस्कृतसम्भाषणं कथं तत्र करणीयम् इति तादृशानि उत्तमानि पुस्तकानि, नित्यदैनन्दिनव्यावहारिकसम्भाषणानि सर्वाणि अपि यदा आङ्ग्लभाषायां स्पोकन् इङ्ग्लिश् भवति तादृशानि स्पोकन् इङ्ग्लिश् सर्वाणि पदानि संस्कृतेन अपि अनूद्य वारं वारं वयं पठेम, पाठयेम, वदेम, वाचयेम च। सः संस्कृतज्ञः निश्चयेन संस्कृतेन भाषते, संस्कृतेन कवित्वान् लिखति, संस्कृतेन सः भगवद्गीतां पठित्वा व्याख्यानं करोति, संस्कृतेन सः निबन्धान् लिखति, व्यासान् लिखति। अपरः शङ्कराचार्यः इव, कालिदासः इव, भवभूतिः इव महान् एकः कविः, पण्डितः, ऋषिश्च भवति, भारतं रक्षति। अतः तादृशः गुणवान् पुरुषः भवेत् इत्युक्ते आदौ तावत् सम्भाषणशिबिरं सम्यक्तया पाठयित्वा संस्कृत किं वद उपस्थापनम्, अभ्यासः, प्रयोगश्च कथम् अस्माभिः तत्र करणीयः, बोधनीयः। अयं तु संस्कृतसम्भाषणम् इत्युक्ते एकं बोधन पठन पाठन किं वदामः केन्द्रितम् अस्ति इति कारणेन पठनेन पाठनेन एव संस्कृतसम्भाषणस्य वारं श्रवणेन च संस्कृतसम्भाषणस्य विकासः भवति इति कारणेन अतः सर्वानपि मनुष्यान् वयं प्रेम्णा आत्मीयेन आलिङ्गनं कृत्वा तनु मन धनं च समर्प्य यदि सम्भविष्यति तर्हि तं संस्कृतज्ञं संस्कृतसम्भाषिणं कर्तुं प्रयत्नं कुर्यामः। कश्चन उपरि मुखं कृत्वा आकाशं प्रति निष्ठीवनं करोति चेत् तद् निष्ठीवनं पुनः तस्य मुखे एव पतेत्, तद्वदेव भवेत् एतदपि। यदि वयं अस्माकं मुखम् उन्नीय मुखम् उपरि कृत्वा यदि वयं निष्ठीवनं कुर्मः किं भवति, तद् निष्ठीवनम् अस्माकम् उपरि एव पतति। एतादृशरूपेण अस्मदीयान् जनान् किं वदामः निन्देम, आरोपयेम, विमर्शयेम,
तर्हि तानि सर्वाण्यपि विमर्शनानि आरोपणानि निन्दनानि च अस्माकम् उपरि एव पतन्ति। अतः वयं त्यागभावनया यदा शङ्कराचार्यः रामानुजाचार्यः मध्वाचार्यः अस्माकं सर्वेपि देवान् पश्येम स्वामिनः जनानपि वयं पश्येम एते सर्वेपि त्यागपरम्परायां तत्र किं तादृशमहानुभावाः राजकीयनेतारः अपि पूर्वकाल नेतॄन् वयं पश्येम एते सर्वेपि समर्पितचित्ताः देशार्थम् एवमेव संस्कृतेः रक्षणार्थं स्वातन्त्र्यार्थं च सर्वेषां जनानां हिताय कल्याणाय भारतस्य विकासाय स्वतन्त्राय समर्पितचित्ताः देशं तेषां देहं त्यक्तवन्तः। ते सर्वेपि महानुभावाः अस्माकं भारतं रक्षितवन्तः। तादृशजनाः अस्माकं किम् आदर्शप्रायाः वर्तन्ते। ते तादृशेषु जनेषु विद्यमानान् सर्वान् अपि गुणान् वयम् आकलय्य गृहीत्वा संस्कृतसम्भाषणकार्यं प्रेम्णा आत्मीयेन अग्रे नेतुं प्रयत्नं कुर्याम। द्वितीयं वाक्यं कर्तव्यं बोधयति, प्रथमं वाक्यम् असन्तोष निराशतां च जनयति, द्वितीयं वाक्यम् उत्साहं विश्वासं च वर्धयति। अतः अस्माभिः सम्यक् विचिन्त्य भाषाप्रयोगः कर्तव्यः। अतः अस्य जिह्वाग्रे वर्तते लक्ष्मी, जिह्वाग्रे वर्तते सरस्वती, जिह्वाग्रे वर्तते सर्वं, जिह्वाग्रे मरणं ध्रुवम्। उत्तमानि पदानि उपयोगं कुर्याम, प्रयोगं कुर्याम, वदेम। गृहे समाजे सर्वत्रापि वयम् अवहेलनात्मकवाक्यानि, अवहेलनात्मकपदानि, अवहेलनात्मककथाः च वयं कदापि न रचयेम। तेन किं भवति, अस्माकं किं वदामः तत्र गौरवमेव समाजे गच्छति। अतः प्रेम्णा वयं जनानां सकाशं गत्वा संस्कृतसम्भाषणशिबिरं चालयित्वा सर्वानपि जनान् संस्कृतसम्भाषणलोकं प्रति आनेतुं प्रयत्नं कुर्याम। मित्राणि, कल्पनां कुर्वन्तु, यदि किं वदामः स्वामिनः सर्वेपि चिन्नजीयर् स्वामी सदृशः स्वामिनः यावन्तः राजकीयनायकाः यावन्तः इदानीम् अस्माकं भारतदेशे मुख्यमन्त्रिणः सन्ति, एते सर्वेपि जनाः एकत्र उपविश्य संस्कृतसम्भाषण आन्दोलनं यदि अग्रे नेतुं कटिबद्धाः भवन्ति तर्हि कीदृशं सुन्दरं दिव्यं संस्कृतसम्भाषण भारतस्य निर्माणं भवितुम् अर्हति इति वयं चिन्तयेम। यस्य अस्ति अनुकूलचिन्तनं सदैव सः अनुकूलभाषां प्रयुङ्क्ते, यस्य च चिन्तनं प्रतिकूलं प्रवर्तते सः प्रतिकूलभाषया व्यवहरति इति इदं यावत् सत्यं तावदेव इदमपि सत्यं भवति। वयम् अस्मासु परस्परम् अनुकूलभाषणस्य भावात्मक प्रारम्भं कुर्मः, तदा तादृशसम्भाषणवातावरणस्य परिणामतः अस्माकं सर्वेषां प्रतिकूलम् अभावात्मकं चिन्तनम् अपि कालक्रमेण अनुकूलं भावात्मकं भविष्यति इत्यपि। नमस्ते।